अस्य श्री त्रैलोक्य मंगल सूर्य कवच महामंत्रस्य ब्रह्मा ऋषि अनुष्टुप छन्दः श्री सूर्य नारायणो देवता धर्मार्थ काम मोक्ष चतुर्विध फल सिद्ध्यर्थे यशो आरोग्य रक्षणे जपे विनियोगः। ह्रां अंगुष्टाभ्यां नमः। ह्रीं तर्जनीभ्यां नमः। ह्रूं मध्यमाभ्यां नमः। ह्रैं अनामिकाभ्यां नमः। ह्रौं कनिष्ठकाभ्यां नमः। ह्रः करतलकरपृष्ठाभ्यां नमः। हां हृदयाय नमः। ह्रीं शिरसे स्वाहा। हूं शिखाय वौषट्। ह्रैं कवचाय हुं। ह्रौं नेत्रत्रयाय औषट्। ह्रः अस्त्राय फट्। सांब सांब महाबाहो शृणु मे कवचं शुभम् त्रैलोक्य मंगलम् नाम कवचं परमाद्भुतम्। यज्ञात्वा मंत्रवित् सम्यक् फलमाप्नोति निश्चितम्। यद्धृत्वा च महादेवो गणानामधिको भवत्। पठनाद्धारणाद् विष्णुः सर्वेषां पालकः सदा। एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः। कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृता। श्रीसूर्यदेवता चात्रा सर्वदीव नमस्कृता। यशो आरोग्य मोक्षेषु विनियोगः प्रकीर्तिता। प्रणवो मे शिरः पातु गृणिर्मे पातु फालकम्। सूर्यो व्यान्नयनद्वन्द्व आदित्यः कर्णयुग्मकम्। अष्टाक्षरो महामन्त्रः सर्वाभीष्टफलप्रदः। ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः। चन्द्रबिम्बं विषादाद्यं पातु मे गुह्यदेशकम्। अक्षरसौ महामन्त्र सर्वत्र तेषु गोपितः। शिरोवह्निसमायुक्तो वामाक्षी बिन्दुभूषितः। एकाक्षरो महामन्त्रः श्रीसूर्यस्य प्रकीर्तितः। गुह्याद्गुह्यातरो मन्त्रो वाञ्छाचिन्तामणिस्मृतः। शीर्ष्यादिपादपर्यन्तं सदा पातु मनुत्तमा। इति मे कथितं दिव्यं त्रिषु लोकेषु दुर्लभम्। श्रीपदं कान्तिदं नित्यं धनारोग्यविवर्धनं। कुष्ठादिरोगशमनं महाव्याधिविनाशनम्। त्रिसन्ध्यं च यः पठे नित्य मरोगी बलवान् भवेत्। बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत्तस्य कवचस्य धारणात्। भूतप्रेतपिशाचाच्च
यक्षगन्धर्वराक्षसः ब्रह्मराक्षसभेताळा न दृष्टिमपि तं क्षमा दूरादेवा पलायन्ते तस्य सङ्कीर्तनादपि भूर्जपत्रे समालिख्य रोचनागरुकुङ्कुमै रविवारे च सङ्क्रान्त्यां सप्ताम्यां च विशेषितः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमज्जगं कृत्वा धारये दक्षिणेकरे शिखाया माधवा कंठे सोपि सूर्यो न संशया इति देकन्धितः सांबा त्रैलोक्यं मंगलाभिदं कवचमु दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं सिद्धिर्हि जायते तस्य कल्पकोटिशतैरपि इति श्रीब्रह्मयामिळे त्रैलोक्यमङ्गलनाम सूर्यकवचं सम्पूर्णम्। अस्य श्रीत्रैलोक्यमङ्गलसूर्यकवच महामन्त्रस्य ब्रह्मा ऋषि अनुष्टुप् छन्दः श्रीसूर्यनारायणो देवता धर्मार्थकाममोक्ष चतुर्विधफलसिद्ध्यर्थे यशो आरोग्यरक्षणे जपे विनियोगः। ह्रां अंगुष्टाभ्यां नमः ह्रीं तर्जनीभ्यां नमः ह्रूं मध्यमाभ्यां नमः ह्रैं अनामिकाभ्यां नमः ह्रौं कनिष्ठकाभ्यां नमः ह्रः करतलकरपृष्ठाभ्यां नमः हां हृदयाय नमः ह्रीं शिरसे स्वाहा हूं शिखाय वौषट् ह्रैं कवचाय हूं ह्रौं नेत्रत्रयाय औषट् ह्रः अस्त्राय फट्। सांब सांब महाबाहो शृणु मे कवचं शुभं त्रैलोक्यमङ्गलं नाम कवचं परमाद्भुतम् यज्ञात्वा मन्त्रवित् सम्यक् फलमाप्नोति निश्चितम् यद्धृत्वा च महादेवो गणानामधिको भवत् पठनाद्धारणाद्विष्णुः सर्वेषां पालकः सदा एवमिन्द्रादयः सर्वे सर्वैश्वर्यमवाप्नुयुः कवचस्य ऋषिर्ब्रह्मा छन्दोऽनुष्टुप् उदाहृता श्रीसूर्यदेवता चात्र सर्वदीव नमस्कृता यशो आरोग्यमोक्षेषु विनियोगः प्रकीर्तिता प्रणवो मे शिरः पातु गृणिर्मे पातु फालकम् सूर्यो व्यान्नयनद्वन्द्व आदित्यः कर्णयुग्मकम् अष्टाक्षरो महामन्त्रः
सर्वाभीष्टफलप्रदः ह्रीं बीजं मे मुखं पातु हृदयं भुवनेश्वरः चंद्रबिंबं विषादाद्यं पातु मे गुह्यदेशकम् अक्षरसौ महामंत्र सर्वत्र तेषु गोपितः शिरोवह्नि समायुक्तो वामाक्षी बिन्दुभूषितः एकाक्षरो महामंत्रः श्रीसूर्यस्य प्रकीर्तितः गुह्याद्गुह्यातरो मंत्रो वाञ्छाचिन्तामणिस्मृतः शीर्ष्यादिपादपर्यन्तं सदा पातु मनुत्तमा इति मेकथितं दिव्यं त्रिषु लोकेषु दुर्लभम् श्रीपदं कांतिदं नित्यं धनारोग्यविवर्धनं कुष्ठादिरोगशमनं महाव्याधिविनाशनम् त्रिसंध्यं च यपटे नित्य मरोगी बलवान् भवेत् बहुना किमिहोक्तेन यद्यन्मनसि वर्तते तत्सर्वं भवेत् तस्य कवचस्य धारणात् भूतप्रेतपिशाचाच्च यक्षगन्धर्वराक्षसः ब्रह्मराक्षसभेताळा न दृष्टिमपि तं क्षमा दूरादेवा पलायन्ते तस्य संकीर्तनादपि भूर्जपत्रे समालिख्य रोचनागरुकुङ्कुमै रविवारे च संक्रांत्यां सप्ताम्यां च विशेषितः धारयेत् साधकश्रेष्ठ श्रीसूर्यस्य प्रियो भवेत् त्रिलोहमज्जगं कृत्वा धारये दक्षिणेकरे शिखाया माधवा कंठे सोपि सूर्यो न संशया इति देकंधितः सांबा त्रैलोक्यं मंगलाभिदम् कवचमु दुर्लभं लोके तव स्नेहात् प्रकाशितम् अज्ञात्वा कवचं दिव्यं योजपेत् सूर्यमुत्तमं सिद्धिर्हि जायते तस्य कल्पकोटिशतैरपि इति श्री ब्रह्मयामिले त्रैलोक्यमंगलनाम सूर्यकवचं संपूर्णम्।